मम वक्त्रे सरस्वती तिष्ठतु। हरिः ॐ। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशया। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय। क्षौं आरोग्यं कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा। क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय।
क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौं आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरि